नमस्कारः, स्वागतमत्र भवतां सर्वेषामस्मिन् संस्कृतवार्ता प्रसारणे। अहमस्मि ज्योतिः। सम्प्रति अद्यतनवार्ताः। लोकसभानिर्वाचनार्थं समायोज्यमाने महासमरे विगतदिवसे अष्टमचक्रान्तर्गतं सप्तसु राज्येषु विकीर्णानां चतुःषष्टिमितानां स्थानानां आन्ध्रप्रदेशविधानसभा कृते च पादोनशतद्वय स्थानानां कृते प्रभूतमात्रिकैः लोकैः सोत्साहं स्वीयमताधिकाराणां प्रयोगो विहितः। छन्दाकलनं प्रायशः शान्तिपूर्णम् एव अवर्तत। केवलं बिहार राज्ये मतदानं केन्द्रस्य बलात् अधिकरण प्रयासे आरक्षिबल गोलिकया एको जनः कालग्रासीभूतः। एतत् शताब्दस्य नवमवर्षापेक्षया एतेषु सप्तसु राज्येषु मतदातॄणां संख्या परिबृंहायिता दरीदृष्टा। पश्चिमबङ्गालराज्ये प्रतिशतं 81 मतदातृभिः स्वीयं मताधिकारं प्रयुज्य कीर्तिमानं स्थापितम्। उत्तरप्रदेश बिहार राज्ययोरपि मतदातॄणां संख्यायां प्रायशः 12 त्रयोदशामिता वृद्धिः अवलोकिता। वाराणस्यां नरेन्द्रमोदी महाभागस्य जनसभानुष्ठानकार्यक्रमस्य अननुमतिकारणात् बीजेपी दलेन यः विरोधप्रदर्शननिर्णयः समाचरितः तं लक्ष्यीकृत्य निर्वाचनायोगेन आश्चर्यं नैराश्यं च अभिव्यक्तीकृतम्। एतद्दलस्य नेत्रे अरुण जेटली महाभागाय प्रेषिते पत्रे निर्वाचनायोगेन भणितं यत् अनुमतिप्रदानविषये विधि वास्तविक परिस्थिति दृशा विधीयमानेषु अपि समाधान प्रयासेषु बीजेपी दलेन विरोध प्रदर्शनानुष्ठानार्थं समाकारितम्। इतः पूर्वं बीजेपी दलेन निर्वाचनायोगः मूकदर्शकत्वेन आक्षिप्तः। सममेव च दलेन तत्रत्य स्थानीय निर्वाचनाधिकारिणं स्वपदात् अपसारयितुम् अपि समाकारितम्। अत्रांतरे निर्वाचनायोगेन भणितं यत् बुद्धिजीवीभिः समं सम्पर्ककार्यकृतं गंगापूजां च अनुष्ठातुम् अनुमतिः प्रदत्ता अस्ति। लोकसभानिर्वाचनार्थं सम्पन्नस्य अष्टमचक्रीयछन्दाकलनानन्तरं साम्प्रतं सर्वाणि अपि राजनीतिकदलानि अन्तिमचक्रार्थं मतदातॄन् समाराधयितुं स्वीयान्त्यनीतीनां प्रारूपणार्थं जवीयस्यागत्या प्रवर्तन्ते। सर्वेषामपि राजनीतिकदलानां शीर्षनेतारः सर्वात्मना प्रयतन्ते। छन्दाकलनस्य नवमचक्रार्थं मे मासस्य 12 अहनि मतदातारः स्वीयमताधिकारान् प्रयोक्ष्यन्ति। असममुख्यमन्त्री तरुण गोगोई विगतदिवसे कोकराझारजनपदस्थितं बालापाड़ाग्रामं निरीक्षितवान्, यत्र एनडीएफबी इति संघटनस्य संदिग्धैः उग्रवादिभिः प्रचालिते गोलिकाकाण्डे 7 जनाः कालग्रासीभूताः, 3 इतरे व्रणिताः अभवन्। श्री गोगोई मृतक परिवार जनान् सम्मिल्य तान् प्रति समवेदनां प्रकाशितवान्। मुख्यमंत्री सहाय्य शिविराणि अपि गतवान्। तत्र च पंडित जनानां कृते सर्वविध सौविध्य सुरक्षा प्रदानार्थं वरिष्ठाधिकारिणः निर्दिष्टवान्। दोषिणः नैव दण्ड परिधितः बहिर्यास्यन्ति इति अपि समाश्वासितवान्। अत्रांतरे कोकराझार जनपदे संचाररोधादेशे 12 कृते शैथिल्यम् अनुमतम्। एतत् शताब्दस्य तुरीये वर्षे इशरतजहां कृत्रिम संघर्षकाण्डे केन्द्रीयान्वीक्षण विभागेन गुजरातस्य गृहमंत्री अमितशाह निर्दोषी घोषितः। अभिकरणेन प्रोक्तं यत् अमितशाहं विरुध्य न हि पर्याप्तरूपेण साक्ष्याणि सन्ति। सममेव अस्मिन् प्रसंगे अहमदाबादारक्षीबलायुक्तः केआर कौशिक महाभागो अपि निर्दोषी प्रोक्तः, स च साक्ष्यत्वेनापि घोषितः। सीबीआई इति अभिकरणेन डीजी वंजारा, पीपी पांडे, जीएल सिंघल सहितेषाम् इतरेषामपि आरक्ष्यधिकारिणां संलिप्तिः अत्र घोषिता। अयं कृत्रिम संघर्षः गुजरातारक्षीबल गुप्तचर विभागयोः संयुक्त रूपेण अनुष्ठितः इति अपि अभिकरणेन प्रोक्तम्। श्रेष्ठता क्रमे पंचम स्थान भाजा सानिया मिर्जा कारा ब्लैक इति अनयोः युगलम हाओ चिंगचान चैनले शीपर्स युग्मं पराजित्य मैड्रिड उन्मुक्त टेनिस स्पर्धायाः उपांत्य चक्रं प्राविशत्।
सानिया युग्मं स्वीय प्रतिस्पर्धी युग्मं चतुरो विरुद्ध्य षड्भिः एकञ्च विरुद्ध्य षड्भिः एकैः पराजितवत्। अनेन सह एव सम्पन्नताम् आप्नोति संस्कृतवार्ता प्रसारणमेतत्। श्वः नूतनाः वार्ताः समुपादाय पुनरागमिष्यामः। भवेत् तावत् शुभं मङ्गलम्।